गृहे गृहे मनयः मनया वसन्ति वसन्ति मनया मनया वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवानां कवयः कवयः देवानां देवानां कवयः कवयः पार्थिवासः पार्थिवासः कवयः कवयः पार्थिवासः पार्थिवासैते पार्थिवासः देवा इदम् इदम् देवा देवा इदम् इदमिदं मे इदमिदं मे सुवर्णस्तमानो मे सुवर्णस्तमानो सुवर्णस्तमानो दिवि दिवि सुवर्णस्तमानो दिवि दिवि देवा देवा दिवि दिवि देवाः देवा वसवो वसवो देवा देवा वसवः वसवो दीर्घं दीर्घं वसवः